श्री गणेशाय नमः। ऋणोचक मंगल स्तोत्रम। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्म विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं या श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमुवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहं। स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभागा भगवन् भक्तवत्सला त्वां नमामि ममाशेष मृणमासु विनाशया ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपि मृत्यवः भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा अतिवक्त्रदुरारार्य भोगमुक्तजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षितश्चात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशभिः श्लोकैः यस्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्म विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं या श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमुवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहं। स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभागा भगवन् भक्तवत्सला त्वां नमामि ममाशेष मृणमासु विनाशया ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपि मृत्यवः भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा अतिवक्त्रदुरारार्य भोगमुक्तजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षितश्चात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशभिः श्लोकैः यस्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्म विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि
नित्यं या श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमुवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभागा भगवन् भक्तवत्सला त्वां नमामि ममाशेष मृणमासु विनाशया ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपि मृत्यवः भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा अतीवक्तृदुरारार्ध्य भोगमुक्तजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षितश्चात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशभिः श्लोकैः यस्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजा कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं या श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमुवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभागा भगवन् भक्तवत्सला त्वां नमामि ममाशेष मृणमासु विनाशया ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपि मृत्यवः भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा अतीवक्तृदुरारार्ध्य भोगमुक्तजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षितश्चात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशभिः श्लोकैः यस्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजा कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं या श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमुवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभागा भगवन् भक्तवत्सला त्वां नमामि ममाशेष मृणमासु विनाशया ऋणरोगादिदारिद्र्यं
ये चान्ये मृत्यवः भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा अतिवक्त्रदुरारार्य भोगमुक्तजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षितश्चरात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशभिः श्लोकैर्यस्तौति च धरासुतं महतीं श्रियमाप्नोति यपरो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं या श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमुवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभागा भगवन् भक्तवत्सला त्वां नमामि ममाशेष मृणमासु विनाशया ऋणरोगादिदारिद्र्यं ये चान्ये मृत्यवः भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा अतिवक्त्रदुरारार्य भोगमुक्तजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षितश्चरात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशभिः श्लोकैर्यस्तौति च धरासुतं महतीं श्रियमाप्नोति यपरो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं या श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमुवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभागा भगवन् भक्तवत्सला त्वां नमामि ममाशेष मृणमासु विनाशया ऋणरोगादिदारिद्र्यं ये चान्ये मृत्यवः भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा अतिवक्त्रदुरारार्य भोगमुक्तजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षितश्चरात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः
एभिर्द्वादशभिः श्लोकैर्यस्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं या श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमुवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारकमहाभागा भगवन् भक्तवत्सला त्वां नमामि ममाशेष मृणमासु विनाशया। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपि मृत्यवः भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा। अतीवक्त्रदुरारार्य भोगमुक्तजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षितश्चात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबला। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यस्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं या श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमुवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारकमहाभागा भगवन् भक्तवत्सला त्वां नमामि ममाशेष मृणमासु विनाशया। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपि मृत्यवः भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा। अतीवक्त्रदुरारार्य भोगमुक्तजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षितश्चात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबला। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यस्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः
एतानि कुजनामानि नित्यं या श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमुवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभागा भगवन् भक्तवत्सला त्वां नमामि ममाशेष मृणमासु विनाशया ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपि मृत्यवः भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा अतीवक्त्रदुरारार्ज्य भोगमुक्तजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षितश्चरात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशभिः श्लोकैः यस्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं या श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमुवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभागा भगवन् भक्तवत्सला त्वां नमामि ममाशेष मृणमासु विनाशया ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपि मृत्यवः भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा अतीवक्त्रदुरारार्ज्य भोगमुक्तजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षितश्चरात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशभिः श्लोकैः यस्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं या श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमुवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभागा भगवन् भक्तवत्सला त्वां नमामि ममाशेष मृणमासु विनाशया
ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपि मृत्यवः भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा अतीवक्त्रदुरारार्य भोगमुक्तजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षितश्चात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशभिः श्लोकैः यस्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा इति श्री ऋणमोचक मंगलस्तोत्रम् सम्पूर्णम्। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं या श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमुवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभागा भगवन् भक्तवत्सला त्वां नमामि ममाशेष मृणमासु विनाशया ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपि मृत्यवः भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा अतीवक्त्रदुरारार्य भोगमुक्तजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षितश्चात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशभिः श्लोकैः यस्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा इति श्री ऋणमोचक मंगलस्तोत्रम् सम्पूर्णम्। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं या श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमुवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभागा भगवन् भक्तवत्सला त्वां नमामि ममाशेष मृणमासु विनाशया ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपि मृत्यवः भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा अतीवक्त्रदुरारार्य भोगमुक्तजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षितश्चात्
विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशभिः श्लोकैः यस्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा इति श्री ऋणमोचक मंगलस्तोत्रम् सम्पूर्णम्।